घोरस्य निषङ्गतिः याते हेतुर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उगाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्ति विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्नि रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्वशीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपभीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते वक्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः। ॐ नमः शिवाय नमः सहमानाय निर्व्याघ्न व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन विशुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृगाविभ्यो जिघापुंसद्भ्यो अनुष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्चरभ्यः प्रकृन्तानां पतये नमो नमः उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्ववद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तिभ्यश्च वो नमो नमः गणाभ्यस्त्रिगुंहतिभ्यश्च वो नमो नमो वृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपद्भ्यश्च वो नमः। ॐ नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपि विष्टाय च नमो मीढुष्टमाय च यशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वरशीयसे च नमो वृद्धाय च समृद्ध्वने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जराय च नमः शीघ्रियाय च शीघ्रियाय च नमः ऊर्ण्याय च स्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च वगर्भाय च नमो जघन्याय च बुद्धनियाय च नमः सोऽभ्याय च प्रतिसर्गाय च नमो याम्याय च क्षेम्याय च नमः रुवर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च आशुरथाय च नमः शूराय च अवभिन्दते च नमो वर्मिणे च वृथिने च नमो विल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च सुधिमते च नमस्तीक्ष्णे शवे च युधिने च
नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूत्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च फूल्याय च नमः पार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्प्याय च भेण्याय च नमः सिकत्याय च प्रवाह्याय च नमः इर्ण्याय च प्रपथ्याय च नमः किगुंशलाय च क्षयनाय च नमः कवर्दिने च पुलस्तये च नमो गोष्ठ्याय च नृत्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रगस्याय च नमः शिष्ट्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च पर्णशद्याय च नमो पगरमाणाय च विघ्नते च नमः आख्यतते च प्रक्षितते च नमो वक्रिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणतेभ्यो नमो विचिन्वत्येभ्यो नमः आर्हतेभ्यो नमः आमीवत्केभ्यः ॐ द्रापे अन्धसस्पते दरिद्रग्नेलोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनामवतु याते रुद्रशिवातरुः श्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागं रुद्राय तपसे कवर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा न श्रमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मिजस्कुर्भिक्षयद्वीराय ममसा विधेमते यच्छञ्चयोष्टमुनरायजे पिता तदश्यामतव रुद्रप्रणीतौ मानो महान्तमतमानोर्भकं मान उक्षन्तमुतमान उक्षितं मानोऽवधीः पितरमोत मातरं प्रिया मानस्तनुवो रुद्ररीरिषः मानस्तोकेतन ये मान आयुषि मानो गोषुमानो अश्वेश्वरीरिषः वीरान्मानो रुद्रभामितोऽवधीरः विष्मन्तो ममसा विधेमते आरात्ते गोघ्न उतपूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नोऽधि च देवब्रूह्यथा च नः शर्म यच्छद्विबर्हा स्तुहि श्रुतङ्गर्तसदैवां मृगन् भीममुपहत्रमुग्रं मृडागरित्रेरुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेत्रवृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामघवद्भ्यस्तु नश्व मीढवस्तोकायतनयाय मृडया मीढुष्टमशिवतमशिवो नः सुमना भव रमे वृक्ष आयुधन्निधाय कृत्यं वसा न आचर पिनाकं बिभ्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निव पन्तुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखा पृथी सहस्राणि सहस्रशो ये रुद्राधिभूम्यां तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्रितिकण्ठाः शर्वाधः क्षमाचराः नीलग्रीवाश्रितिकण्ठादिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो शिखासक्तवर्तिनः ये अन्येषु विविध्यन्ते पात्रेषु भवतो जनानो ये पथाम्बथ रक्षय ऐलवृता यव्युधः ये तीर्थानि प्रचरन्त सृगावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याङ्येऽन्तरिक्षे ये दिव्येषामन्नं वातो वृषभशवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु ते यन्विष्मो यश्च नो द्वे स्थितं भोजं भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतातु एते सहस्रमयुतं वाशां मृत्यो मर्त्याय हन्तवे ॐ तां यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा
मृत्यवे स्वाहा प्राणानां ग्रन्थिरसरुद्रो महाविशान्तकः तेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवों सर्वापमृत्युर्नश्यत्यायुर्वर्धताम् ओम अज्ञा विष्णु सजोषसे मावृद्धन्तु वाङ्गिरः युम्नैर्वाचे भ्रागतं वादष्टमे प्रसवष्टमे प्रजदिष्टमे प्रचदिष्टमे धीतिष्टमे प्रदुष्टमे स्वरष्टमे श्लोकष्टमे शरावष्टमे सुरदिष्टमे ज्योतिष्टमे सुवष्टमे प्राणष्टमे पानष्टमे ज्ञानष्टमे शिष्टमे चित्तञ्चमे आधीतञ्चमे वाक्चमे मनष्टमे चक्षुष्टमे श्रोत्रञ्चमे दक्षष्टमे बलञ्चमे ओजष्टमे सहस्टमे आयुष्टमे जराचमे आत्माचमे तनूष्टमे शर्मचमे वर्मचमे इङ्गानिचमे स्थानिचमे परोगुंसचमे शरीरानिचमे ज्यैष्ठ्यञ्चमाभिपत्यञ्चमे मन्युष्टमे भामष्टमे मष्टमे म्भष्टमे जयमाचमे महिमाचमे परिमाचमे वृद्धिमाचमे वर्षमाचमे द्राघ्युयाचमे वृद्धञ्चमे वृद्धिष्टमे सत्यञ्चमे श्रुद्धाचमे जगच्चमे धनञ्चमे वशष्टमे त्वशिष्टमे क्रीडाचमे मोदष्टमे जातञ्चमे तदिष्यमाञ्चमे सूक्तञ्चमे सुकृतञ्चमे वित्तञ्चमे वेद्यञ्चमे भूतञ्चमे भविष्यच्चमे अर्धञ्चमर्ध्यष्टमे क्लुप्तञ्चमे क्लुप्तिष्टमे मतिष्टमे सुमतिष्टमे सञ्चमे विकिष्टमे प्रियञ्चमे कामष्टमे कामष्टमे सौमनसष्टमे भद्रञ्चमे श्रेयष्टमे वस्यष्टमे यशष्टमे भगष्टमे द्रविणञ्चमे यन्ताचमे धर्ताचमे क्षेमष्टमे धृतष्टमे विश्वञ्चमे महष्टमे संविच्चमे ज्ञात्रञ्चमे सूष्टमे प्रसूष्टमे सीरञ्चमे लयष्टपार्धञ्चमे वृतञ्चमे यक्ष्मञ्चमे नामदिच्चमे जीवादिष्टमे दीर्घायुत्वञ्चमे नमित्रञ्चमे भजिञ्चमे सुगञ्चमे शीलञ्चमे सुषाचमे सुदनञ्चमे ओम शांति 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 ओम ऊर्चमे सुमृताचमे वयश्चमे रसश्चमे घृतञ्चमे मधुचमे सिद्धिश्चमे स्वीदिष्टमे वृशिष्टमे वृष्टिश्चमे जैत्रञ्चमभिद्यञ्चमे रेष्टमे नायश्चमे वृष्टञ्चमे वृष्टिश्चमे बहुचमे प्रभुचमे बहुचमे भोजश्चमे पूर्णञ्चमे पूर्णतरञ्चमे क्षिरश्चमे कोयवाश्चमे नञ्चमे क्षुच्चमे प्रियहजश्चमे यवाश्चमे माशाश्चमे तलाश्चमे मुक्काश्चमे खल्वाश्चमे गोधूमाश्चमे मसुराश्चमे प्रियङ्गवश्चमे नवश्चमे श्यामाकाश्चमे नीवाराश्चमे अस्माच्चमे मृत्तिकाचमे करयश्चमे पर्वताश्चमे सपताश्चमे वनस्पतयश्चमे हन्यञ्चमे यश्चमे शेषञ्चमे त्रिपुश्चमे श्यामञ्चमे लोहञ्चमे न्यश्चम आपश्चमे वीर्धश्चमे ओषधयश्चमे पृष्ठपक्ष्किञ्चमे पृष्ठपक्ष्किञ्चमे ग्राम्याश्चमे बसव आरण्याश्च यज्ञनकल्पन्तां वित्तञ्चमे वित्तिश्चमे भूतञ्चमे भूतिश्चमे वसचमे वसतिश्चमे कर्मचमे शक्तिश्चमे अर्थश्चम एमश्चम इतिश्चमे पितिश्चमे अग्निश्चम इन्द्रश्चमे सोमश्चमे इन्द्रश्चमे सविताचमे इन्द्रश्चमे सरस्वतीचमे इन्द्रश्चमे बृहस्पतिश्चमे इन्द्रश्चमे मित्रश्चमे इन्द्रश्चमे विष्णुर्विष्णुर्विष्णुर्विष्णुः ओम दक्षिणोरावृणीमहे गातुं यज्ञपतये दैवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातुभ्यः शतं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओम शान्तिः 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 ओम सहस्रशीर्षा वृषसहस्राक्षसहस्रपात् सभोमं विश्वतो भृत्वाप्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यं भूतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमातोच्यायागुष्टपुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यज्ञामतु शासनाशने अभि तस्मात् विराट जायिता विराजोऽधिपुरुषः स जातोऽत्यधिष्ठितावष्टाद्भुविमथो परः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्मैथुनः शरद्भिः सप्त अस्यासन्दर्धयः त्रिसप्तसमितः कृताः देवा यज्ञं तन्मानाः अवर्धनं पुरुषं पशुं यज्ञं वर्षचक्रौक्षं पुरुषं जातमकृतः तेन देवा यजन्ता साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वतः सम्भृतं पुरुषदाज्यं पशुगुस्तागुश्चत्रेवा यव्यानो आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वतः तस्सामानयज्ञरे छन्दागुंसजज्ञरे तस्मात् यजुस्तस्मात् जायत तस्मादश्वा अजायन्ता यकेच भयातुतः गावो हजज्ञरे तस्मात् जाता अजावयः यत्पुरुषं यद्भूपतिधाव्यकल्पयन् मुखं किमस्य गौ बाहुः बाहुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजं यकृतः पूरुदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दशश्रोत्रात्
तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विविधनुयदास्ते धाता पुरस्ताद्यमुदा जहारा शुक्रः प्रविद्वान् वृद्धशस्त्रदस्रः तमेवं विद्वान् अमृतः भवतीराण्यः पन्था अयनाय विद्यते ॐ यज्ञेन यज्ञमयजन्तदेवास्तानि धर्मान् प्रथमान्यासन् ते हनाकं महिमानः सचन्तेऽत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथग्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः जायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवाग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्या तस्य देवा तन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा ॐ तच्छंयोरावृणीमहे गातं यज्ञाय गातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिकाकभे सजं शन्नो अस्तिद्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येम क्षुद्रजत्राः स्थिरैरङ्गैः स्तुष्टुवांसस्तनूभिः विजसेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 नमो ब्रह्मणे नमो अस्त्रज्ञये नमः पृथिव्यै नमो औषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 ॐ पृथिवी शान्ता शान्तिना शान्ता सामे शान्ता शुचगुं समयतु अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं समयतु यौ शान्ता साधुक्येन शान्ता सामे शान्ता शुचगुं समयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्द्यौ शान्तिर्दिशः शान्तिरवान्तर दिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरावः शान्तिरौषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्ति प्रजा शान्तिरश्वः शान्तिर्पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्ति शान्तिरेव शान्ति शान्तिर्मे अस्तु शान्तिः ॐ सन्त्वा सिञ्चां यजुषा प्रजामायुर्धनं च ॐ शान्तिः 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 शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ मित्रोऽसि वरुणोऽसि समहं विश्वैर्देवैः क्षत्रस्य नाभिरसि क्षत्रस्य योनिरसि स्यो नामासीद सुषदामासीद मात्वा हिंसीत् मामा हिंसीत् विषसादधृतव्रतो वरुणः विष्णुर्विष्णुर्विष्णुर्विष्णुः ॐ एते सहस्रमयितं वासा मृत्योर्मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसुरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमोर्द्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः ॐ नमः शिवाय श्रीरुद्राय नमः।
श्रीरुद्राय नमः पातालभोगेश्वराय नमः क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः ॐ नमः शिवाय नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन विशुद्धिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते अस्तायूनां पतये विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्रीरुद्राय नमः ओम एकदन्ताय नमः ओम कपिलाय नमः गजकर्णकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः विघ्नराजाय नमः अंगनाधिपाय नमः ओम धूमकेतवे नमः अंगनाध्यक्षाय नमः फालचन्द्राय नमः ओम गजाननाय नमः वक्रतुण्डाय नमः शूर्पकर्णाय नमः ओम हेरम्बाय नमः स्कन्दपूर्वजाय नमः सर्वसिद्धिप्रदायकाय नमः वो भूर्भुवस्सुवराप ओम तये नमो नमः अलङ्करणार्थक्षतैः पुष्पैः पूजया श्रीरुद्राय नमः पातालभोगेश्वराय नमः पातालभोगेश्वर स्वामिनः पार्वती परमेश्वरी समेत आलय परिवाराधिष्ठान देवता समेत श्री मौद्गल्य महर्षिणः श्री पातालभोगेश्वर स्वामिने नमो नमः श्रीरुद्राय नमः ओम स्वामिनः त्र्यम्बकेन जामहे सुगन्धिं पुष्टिवर्धनं मुर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतादिस्थापनमुद्रान्तर्शयित्वा ॐ पीठमध्याधारसत्यै नमः कूर्माय नमः वराहाय नमः अनन्ताय नमः दिग्गजेभ्यो नमः प्राक्द्वारे द्वारे श्री नमः धात्रे नमः धात्रे नमः दक्षिणद्वारे द्वारे श्री नमः चण्डाय नमः प्रचण्डाय नमः पश्चिमद्वारे द्वारे श्री नमः बलाय नमः प्रबलाय नमः मध्ये उत्तरद्वारे द्वारे श्री नमः बलाय नमः प्रबलाय नमः मध्ये चक्षत्यै नमः मायाशक्त्यै नमः क्रियाशक्त्यै नमः दुर्गाय नमः गणपतये नमः क्षिञ्चेत्रबालगं मध्ये श्वेतद्वीपमध्ये कल्पवृक्षाय नमः कल्पवृक्षस्याधस्तादत्र सिंहासनाय नमः सिंहासनमध्ये श्री पार्वती परमेश्वरी समेत श्री पातालभोगेश्वर स्वामिने नमो नमः ओम श्रीरुद्राय नमः त्र्यम्बकेन यजामहे सुगन्धिं पुष्टिवर्धनं मुर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् स्वामिनः सद्योजातं प्रपद्यामि इत्यावाहयामि ओम सद्योजाताय वै नमो नमः इत्यासनं समर्पयामि भवे भवेन श्रीरुद्राय नमः पादयोः पाद्यं समर्पयामि अतिभवे भव स्वामामस्तयोर्घ्यं समर्पयामि भगवद्भवाय नित्याचमनीं समर्पयामि वामदेवाय नमः स्नानं समर्पयामि ज्येष्ठाय नमः वस्त्रं समर्पयामि श्रेष्ठाय नमः उपवीतं समर्पयामि रुद्राय नमः आभरणं समर्पयामि ओम श्रीकालाय नमः ओम श्रीकालाय नमः गन्धान् धारयामि कालाय नमः गन्धान् धारयामि कलविकरणाय नमः ओम इत्यक्षतान् समर्पयामि ओम भवाय देवाय नमः सर्वाय देवाय भीषणाय देवाय नमः वैश्वदेवाय देवाय मुद्राय देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः ओम श्रीरुद्राय नमः ओम बलाय नमः ओम श्रीरुद्राय नमः ओम बलाय नमः परिमलधूपमाघ्रापयामि ओम यत्पुरुषं यतधोगतधाव्यकल्पयन्नमुखङ्किमस्य कौ बाहु कागुरुपादाविष्येते ओम ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यद्वैश्यः वद्भ्यागुं शूद्रो अजायत श्रीरुद्राय नमः ओम बलाय नमः दीपं दर्शयामि साक्षात् प्रत्यक्ष दीपं दर्शयामि परप्रमथनाय नमः साक्षात् प्रत्यक्ष दीपं दर्शयामि सर्वभूतदमनाय नमः काले नैवेद्यं नमः ओम अथ नैवेद्यं दुर्गादेवस्थितिमहेधिजनः प्रचोदयातु सत्यं वर्तेन प्रशंसामूर्तं स्मृतवस्त्रमसि श्री पार्वती परमेश्वरी समेत श्री पातालभोगेश्वर स्वामिने नमो नमः अदलीफलपूर्वक नारिकेलशुक्रान् निवेदयामि प्राणाय स्वाहा पानाय स्वाहा ज्ञानाय स्वाहा दानाय स्वाहा स्मानाय स्वाहा मध्ये मध्ये पानीयं समर्पयामि अमृताभिधानं सततभोजनं समर्पयामि हस्तपादौ प्रक्षाल्य मुखे शुद्ध आचमनीयं समर्पयामि मनोन्मनाय नमः श्री पार्वती परमेश्वरी समेत पातालभोगेश्वर स्वामिने नमो नमः ताम्बूलं समर्पयामि सर्वनामन्तरं शुद्ध आचमनीयं समर्पयामि अथ नीराजनं पातालभोगेश्वर स्वामिने ओम
शुद्धाचमनीयं समर्पयामि नमस्करोमि हर नमः पार्वतीपतये हर हर महादेव हर लक्ष्मीरमण वरद गोविंद गोविंद ओं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयातु श्रीरुद्राय नमः वेदोक्त दिव्य सुवर्ण मंत्र पुष्पांजलिं समर्पयामि ओं ईशान सर्व विद्यानां ईश्वर सर्वभूतानां ब्रह्माधिपतिर् ब्रह्मणोऽधिपतिर् ब्रह्म शिवो मे अस्तु सदा शिवमात्म प्रदक्षिण पूर्वक नमस्कारान् समर्पयामि नेन श्रीरुद्र प्रीतया अर्चनं भगवान् सर्वात्मकः तत्फलं श्री पार्वती परमेश्वरी समेत श्री पाताल भोगेश्वर स्वामिनः दिव्य चरणारविन्दार्पितमस्तु अनेन पुनः पूजां करिष्ये ओम श्रीरुद्राय नमः ओम सत्योजातं प्रपद्यामि इत्यावाहयामि सत्योजाताय वै नमः इत्यासनं परं भवेन इति पादयोः समर्पयामि भवे भवस्वामस्ति अर्घ्यं समर्पयामि भगवद्भवान् इत्यात्मने समर्पयामि देवाय नमः श्रीरुद्राय नमः ओम विग्रहदेवनमस्ते सर्वहायास्ते शास्त्रमेतजान्यमस्मन्नेव बन्धुताः श्रीरुद्राय नमः श्रीरुद्रस्यानुष्ठच्छन्दः चन्द्रसमूर्ति स्वरूपो योसावादित्य पवनपुरुषस्य रुद्राग्निकरतसारमायां कायागं श्रीरुद्राभिषेकेन योगः ओम सकलस्य श्रीरुद्राध्याय श्रीरुद्र देवतायिका गायत्री छन्दः तिस्रः शुभः तस्य पंक्तय सप्तानुष्ठुभः सुवेजत्य परमेश्वरी श्री पार्वती परमेश्वरी समेत पाताल भोगेश्वर स्वामिनः प्रीत्यर्थ भस्माभिषेकाध्ययन योगः ओम नमः शम्भवे चाग्निहोत्रा प्रेमगुष्ठाभ्यम योगभवे च दर्शवर्णमासात्म दर्शनी भैरम चन्द्राय च चातुर्मास्यात्मने मध्यमा भैरमवेश्वराय च नरूढवसुबन्धात्मनानामिका भैरम शिवाय च ज्योतिष्ठमात्मने कनिष्ठिका भैरम शवत्राय च सर्वप्रत्वात्मने कर्दमुष्टा भैरम नमः शम्भवे चाग्निहोत्रात्मने हृदयाय नमः योगभवे च दर्शवर्णमासात्मने सरसे स्वाहा नमः चन्द्राय च चातुर्मास्यात्मने शिखाय विशुद्धमयस्कराय च नरूढवसुबन्धात्मने पूजाय नमः शिवाय च ज्योतिष्ठमात्मने त्रत्रयाय वसुरे शवत्राय च सर्वप्रत्वात्मनास्त्राय फटु भूर्भुवस्वरविदिग्बन्धः ध्यानम् ओम आपातारणभस्थलान्तभुवन ब्रह्माण्डमा विस्फरज्योतिस्फाटिकलिङ्गमौलिविलसत् पूर्णेन्दुवान्तामृतैः अस्तोकाग्रतरक्रमीशमनिसमृद्रान्वाकाञ्चबन्ध्याये दीप्सितसिद्धये धृतिवतम् विप्रभिषिञ्चेच्छिवम् ब्रह्माण्डव्याप्तदेहाभसदहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कबद्धाः कलितशशिकलाश्चण्डको दण्डहस्ताः त्रियक्षार्द्राक्षभूषाः प्रणतभयहराः शाम्भवा मूर्तिभेदाः रुद्राश्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तसौख्यम् ओम श्रीरुद्राय नमः ओम श्रीरुद्राय नमः ओम शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे धनश्च मे द्रविश्च मे यन्ताश्च मे भक्ताश्च मे क्षेमश्च मे धृतश्च मे विश्वश्च मे महश्च मे सुविश्च मे ज्ञात्यश्च मे सुहृश्च मे प्रसूश्च मे वीरश्च मे भजश्च मे अर्जुनश्च मे अमृतश्च मे लक्ष्मणश्च मे नामयश्च मे श्रीवासश्च मे दीर्घायुष्मञ्च मे नमिश्रञ्च मे भजञ्च मे सुगञ्च मे शयनञ्च मे सुषाच मे सुदिनञ्च मे ओम शांति शांति शांतिः ओम श्रीरुद्राय नमः ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयातु तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयातु ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इषशिवतमा शिवं बभूवते धनुः शिवाशरव्या यात पतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवातन्तमजागरितन्ताभुजाकुशीः यामुसिन्दिरितन्तहस्ते विघ्नस्वस्तरे शिवाङ्गरित्रताङ्गुर्माहिपुंसीः पुरुषं जगतु शिवेन वदसात्वादरिसाक्षावदामसि यथा नः सर्वमिज्जगतलक्ष्मगुं सुमना असतु अध्यवोचदन्ति वक्ता प्रथमोदयीर्योऽभिषतु अभिवश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रस्य मङ्गलः ये चेमागुं रुद्रा अभितो दृक्षश्रिताः सहस्र सो वै सागुं हेड ईमहे असौ यो वसर्पति नीलग्रीवो विलोहितः
उतैनं गोपा अदृशन्नदृशन्नुद हार्यः उतैनं विश्वभूतान्य सदृष्ट्वा मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रपञ्च धन्वनस्तवम्भयो रात्रियोज्यां याश्च ते हस्त इषवः पराता भगवो बपा अवतत्यधनुस्वगं सहस्राक्षसते सुते निशीर्य शय्यानामुखा शिवोनस्तुमनाभवात् विद्यन्धनस्तपर्दिना विसंयोपानवापुपुता अनेशन्नस्येषवाधुरस्य निषन्दति जाते हे सर्मे दृष्टमहस्ते बभूवते धनुः तयास्मान् विश्वकस्त्वम यक्ष्मजा परिभुजा नमस्ते अस्त्वायुधायाना तताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अथो यपिशुधस्तवारे अस्मन्निधे हितम् ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमो हिरण्यवाहवे सेनाङ्गे दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्वसीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः ॐ नमः शिवाय नमः सहमानाय व्याधिनीनां पतये नमो नमः ककुभाय निसङ्गिने सेनानां पतये नमो नमो निसङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघापुंसद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्चरभ्य प्रवृन्तानां पतये नमो नमः उष्णीषिने गिरिचराय कुलुञ्चानां पतये नमो नमः किशुमभ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्धियद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः ॐ नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगनाभ्यस्त्रिगुंहतिभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमः मृगयोभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः ॐ नमः शिवाय नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपद्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मेढष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो
वृद्धाय च समृद्धवने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जराय च नमः शीघ्रियाय च नमः ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च ओम नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः स्वभ्याय च प्रतिसर्ग्याय च नमो व्याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च सुरथाय च नमः शूराय च वभिञ्जते च नमो वर्मिणे च वरुधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च लीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमो नाद्याय च वैशन्ताय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषुधिमते च नमस्तीक्ष्णे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वथ्याय च नमः काट्याय च लीप्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः पूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च हर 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 नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च वाक्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाद्याय च नमः षष्प्याय च फेण्याय च नमः सिकत्याय च प्रभात्याय च नमः हिरण्याय च प्रवथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च वृत्याय च नमः स्तल्भ्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रदस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्ण्याय च नमः पर्ण्याय च वर्णशद्याय च नमो पग्रमाणाय च भिघ्नते च नमः आक्षिदते च प्रक्षिदते च नमो भक्तिरिकेभ्यो देवानागुं हृदयेभ्यो नमो क्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ओम द्रापे अंधस्पते दरिद्रन्नीललोहित एषां पुरुषाणाम् एषां वसूनां माभेर्मा रोमो एषां किञ्चन ममतु यातेर्द्र शिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडति वसे इमागुं रुद्राय तमसे कपद्दिने क्षयद्वीराय प्रभरामहे मतिं यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृतिक्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्चमुनराय जे पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्धतं मान उक्षन्त मुतमान उक्षितं मानो बधीः पितरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीर्षः मानस्वकेतनगे मान आयुषि मानो गोषुमानो अश्वे शरीर्षः वीरान् मानो रुद्रभामितो बधीर्हविष्मन्तो नमसा विधेमते आरात्ते बोघ्न उदपूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षाचुनाथ देव ब्रो यथा च न शर्म यच्छ विबर्हाः
स्तुहि श्रुतं गर्तसदं युवानं मृगन्न भीम मुपहत्रमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तपरिद्वेषस्य दुर्मतिरखायोः अवस्थिरामथवद्भ्यस्तनुष्वभीष्वस्तोकाय तनयाय मृडय मेढस्तमशिवतमशिवो नः सुमना भव परमे वृक्ष आयतन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि विगृतविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रथा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्राधिभूम्या तेषागं सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यग्नवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा सर्वा अधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो शिखासक्तपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु भवतो जनानो ये वथाम्बधिरक्षय ऐलप्रदायव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो न शङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागं सहस्रयोजने वा धन्वानि तन्मसि ॐ य असौ ॐ सहस्राणि सहस्रथा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्राधिभूम्यां तेषागं सहस्रयोजने वा धन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा सर्वाधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो शिखासक्तपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु भवतो जनानो ये पथाम्बधिरक्षय ऐलप्रदायव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो न शङ्किनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागं सहस्रयोजने वा धन्वानि तन्मसि ॐ नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिव्ये सामन्नं वातो वरुषमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते न प्रणयञ्चते यद्विष्णो यश्च न द्वे स्थितं भो जम्भे दधामि त्रयम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षी यमामृतातु ये ते सहस्रमयुतं वासा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसृद्रोमा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ अग्नाविष्णोसजोषसेमा वर्धन्तु वाङ्गिरः पुण्यैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रकृतिश्च मे प्रसिद्धिश्च मे धैर्यश्च मे कृतश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे बाणश्च मे ज्ञानश्च मे सुश्च मे चित्तं च माधीतिं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे रक्षश्च मे बलं च ओजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे अंगानि च मे स्थानि च मे परोगंसि च मे शरीराणि च मे ओम नमः शिवाय जैष्ठ्यं च आधिपत्यं च मे मन्युश्च मे भ्रामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राग्या च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुखं च मे सुपथं च मे अर्धं च मे अध्यश्च मे गुप्तं च मे
क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे ओम शंच मे मजश्च मे प्रज्ञश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे गन्ता च मे धत्ता च मे क्षेमश्च मे घृतश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे शीरञ्च मे लजश्च महर्तञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ओम ऊर्च मे सुमृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सिद्धिश्च मे सपीतिश्च मे कृशिश्च मे वृष्टिश्च मे चैत्रञ्च मे औद्धत्यञ्च मे रयश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे बहुच मे प्रभुच मे बहुच मे भूजश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षतिश्च मे पूयवाश्च मेऽन्नञ्च मे क्षुच्च मे बृहदश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे ओम शांति शांति शान्तिः ओम नमः शिवाय तच्छंयोरामृणीमहे गात्रं यज्ञाय गात्रं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्ववञ्जिगात् भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 ॐ सहस्रशीर्षा वृषसहस्राक्षः सहस्रपात् भौमं विश्वता वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष वेदकं सर्वं यद्भूतं यच्छभव्यं तामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमातोज्यायागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्वोदय पुरुषः पादोऽस्येहा भवात् पुरः ततो विश्वं यक्रामतु शासनान शने अभि तस्मात् विराट जायता विराट पुरुषः स जातात्यरिच्यता पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्पतां सन्तस्य सीदाच्यं ग्रीष्म यद्धमशरद्धविः सप्तास्या संपरिधयः त्रिसप्त समिधा प्रताः देवा यज्ञं तन्वानाः अबद्धरन् पुरुषं पशुं तयज्ञं बर्हिष प्रोक्षन्न पुरुषं जातमग्रतः तेन देवा यजन्ता साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वहुतः अमृतं प्रसदाच्यं वसोपस्ताश्चक्रे वायुज्ञानो अरण्यां ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः तस्सामानजज्ञरे छन्दापुंसजज्ञरे तस्मात् यजुस्तस्मादजायत तस्मादश्वाजायन्ता ये केचोभयाततः गावः यज्ञरे तस्मात् जाता अजावयः यत्पुरुषं यदधुः कथिताद्य कल्पयन् मुखं किमस्य कौ बाहु का गुरुपादा उच्येते ॐ ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः पृतः ऊरु तदस्य यद्वैश्यः प्रभ्यागुम् शूद्र अजायत चंद्रमा मनसो जातः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रातो तथा लोपागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि चित्य धीरः नामानि कृत्वा भिवतं यदास्ते धाता पुरस्ताद्यमुदा जहारा शुक्रः प्रविद्वान् प्रतिशस्ततस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्थात् अजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन्देहनाकं महिमानस्य चिन्तेऽत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथग्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजान्नमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्थात् विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्य
देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मणं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा तच्छंयोरावृणीमहे गातं यज्ञाय गातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वमधिगातु भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 ॐ जातवेदसे सुनवाम सोममराति यतो निदः त्रिवेदः सनः परुषदति दुर्गाणि विश्वानादेव सिन्धुं दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफले सुदुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं वारयानव्यो अस्मान् स्वस्ति भरति दुर्गाणि विश्वा पूश्च पृथिवी बहुला न उर्वी भवातोकाय तनयाय संयोः विश्वाननो दुर्गः जातवेदः सिन्धुं ननाव दुरिताति परिषि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तरूणां प्रतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सधस्थातु सनः परुषदिति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रद्राशिकमीड्यो अध्वरेषु सनाच्छहोता नव्यश्च सत्स्ये स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यं च सौभगमायुधस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णो रणुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्तान् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयातु भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्ट्वागुंसस्तनुभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योरिश्च नेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्तिः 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 नमो ब्रह्मणे नमो स्वग्नये नमः पृथिव्यै नमो ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ शान्तिः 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 ॐ पृथिवी शान्ता शान्तिना शान्ता सामे शान्ता शुचगुं शमयतु अंतरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तगुं शुचगुं शमयतु यौ शान्ता सादित्येन शान्ता सामे शान्ता शुचगुं शमयतु पृथिवी शान्तिरन्तरिक्षगुं शान्तिर्यौ शान्तिर्दिशः शान्तिरवान्तर दिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरावः शान्तिरौषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः ॐ सद्वासिजाम यजुषा प्रजामायुद्धनं च ॐ शान्तिः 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 ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्पर्यमा शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना
सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति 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 ओम एते सहस्रमयुतं वासा मृत्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा प्राणानां गृध्रसृद्रोमा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः गौरीमिमाय शरणाय गच्छत्येकपदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे बभूवसि सहस्राक्षरा परमेद्यमन्न हर नमः पार्वतीपतये हर हर महादेव हर ओम नमः शिवाय श्री रुद्राय नमः ओम ज्येष्ठाय नमः वस्त्रं समर्पयामि ओम ज्येष्ठाय नमः वस्त्रं समर्पयामि ओम श्रेष्ठाय नमः उपवीतं समर्पयामि श्रेष्ठाय नमः उपवीतं समर्पयामि ओम रुद्राय नमः आभरणं समर्पयामि ओम कालाय नमः ओम कालाय नमः ओम कालाय नमः गन्धान् धारयामि ओम कलविकरणाय नमः इत्यक्षतान् समर्पयामि ओम भवाय देवाय नमः ओम सर्वाय देवाय नमः ओम ईशानाय देवाय नमः ओम वसुपतेर्देवाय नमः ओम रुद्राय देवाय नमः ओम उग्राय देवाय नमः ओम भीमाय देवाय नमः ओम महते देवाय नमः ओम भवस्य देवस्य पत्न्यै नमः ओम सर्वस्य देवस्य पत्न्यै नमः ओम ईशानस्य देवस्य पत्न्यै नमः ओम वसुपतेर्देवस्य पत्न्यै नमः ओम रुद्रस्य देवस्य पत्न्यै नमः ओम उग्रस्य देवस्य पत्न्यै नमः ओम भीमस्य देवस्य पत्न्यै नमः ओम महतो देवस्य पत्न्यै नमो नमः ओम नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमस्ताराय नमः शम्भवे च मयो भवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आकार्याय च लाड्याय च नमः षष्ट्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्ट्याय च हरित्याय च नमो लोप्याय चोल्लप्याय च नमः ऊर्व्याय च शून्याय च नमः पर्ण्याय च पर्णशय्याय च नमो पगुरमानाय च भिघ्नते च नमः आक्षिदते च प्रक्षिदते च नमो वक्रिकेभ्यो देवानां हृदयेभ्यः नमो क्षीणकेभ्यो देवानां हृदयेभ्यः नमो चिन्वत्केभ्यो देवानां हृदयेभ्यः नमः आनर्हतेभ्यो देवानां हृदयेभ्यः नमः आमीवत्केभ्यो देवानां हृदयेभ्यः ओम नमः शिवाय ओम बलाय नमः ओम बलाय नमः प्रत्यक्ष प्रज्वलित दीपं दर्शयामि प्रत्यक्ष प्रज्वलित दीपं दर्शयामि धूप दीपांतरं शुद्ध आचमनीयं समर्पयामि काले नैवेद्यं ददाति श्री रुद्राय नमः
ओम भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं वर्तेन प्रसञ्चामृतं समृतोऽवस्त्रमसि। ओम श्री आलय परिवार देवता समेत श्री पार्वती परमेश्वरी समेत श्री पाताल भोगेश्वर स्वामिने नमो नमः। कदली फल नारिकेल शकल शुष्क खर्जूर शुष्क द्राक्षा निवेदयामि। ओम नमः शिवाय। ओम प्राणाय स्वाहा पानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा। मध्ये मध्ये पानीं समर्पयामि। अमृतावधान सूत्रावचनं समर्पयामि। हस्तवद वृक्षं खे शुद्ध आचमनीयं समर्पयामि। ओम मनोन्मनाय नमः। ओम नमः शिवाय। ओम मनोन्मनाय नमः। श्रीरुद्राय नमः। मनोन्मनाय नमः। ताम्बूलं समर्पयामि। चरवनानन्तरं शुद्ध आचमनीयं समर्पयामि। अघोरेभ्यः इति नीराजनम्। ओम नमः शिवाय। अघोरेभ्यः इति नीराजनम्। नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि। ओम नमस्करोमि। श्रीरुद्राय नमः। श्रीरुद्राय नमः। कर्पूरामृतवैभवं नीराजनानन्तरं श्रीरुद्राय नमः। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ओम राजाधिराजाय प्रसह्यसाहिने नमो वै श्रवणाय ब्रह्मणे समेता मानता मतामाय वक्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ओम तद्ब्रह्मा ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्परो नमः। तत्सत्यभूतेषु गुहायां विश्वमूर्तिषु त्वयज्ञस्त्वं शक्तारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदाप आपोज्य वीरसौमतं ब्रह्म भूर्भुवस्सुवरम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिर्ब्रह्मणोऽधिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। वेदोक्तदिव्यस्वर्णमन्त्रं पुष्पाञ्जलिं समर्पयामि। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिर्ब्रह्मणोऽधिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। ओम नमः शिवाय। श्रीरुद्राय नमः। वेदोक्त दिव्यस्वर्णमन्त्र पुष्पाञ्जलिं समर्पयामि। भावनया आत्मप्रदक्षिणपूर्वक नमस्कारान् समर्पयामि। ओम छत्रचामराद सर्वोपचार पूजान् समर्पयामि नमः। ओम नमः शिवाय। ओम नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अंबिकापतये उमापतये पशुपतये नमो नमः। अनेन श्री पार्वती परमेश्वरी समेत पाताल भोगेश्वर स्वामी श्रीरुद्राय नमः। पाताल भोगेश्वराय नमः। श्री पार्वती परमेश्वरी समेत श्री पाताल भोगेश्वर स्वामिने नमो नमः। कर्पूरानंद मंगल दिव्य वैभव नीराजनंदर शयामि। नीराजनानन्तरं शुद्धाचमनीयं समर्पयामि। नमस्करोमि। हर नमः पार्वती पतये हर हर महादेव हर। ध्यानम्। ओम आपातारंभस्थलान्त भुवन ब्रह्माण्डमा विस्फुरज्योतिस्फाटिकलिङ्गमौलिविलसत् पूर्णेन्द्रवान्तामृतैः श्लोकामृतलोकमीशमनिसमुद्रान्वाकाञ्जपन्नो
धियायेदि सिद्धये धृजविदं विप्राभिषिञ्चेत् शिवं ब्रह्माण्डव्याप्तदेहा भसदेहि मरुचा भासमाना भुजङ्गैः कण्ठे काला कवर्गा कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षभूषा प्रणतभयहरा शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम् ॐ नमः शिवाय श्री पार्वती परमेश्वरी समेत ॐ श्री पातालभोगेश्वर स्वामिने नमो नमः ॐ शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनश्च मे भद्रश्च मे श्रेयश्च मे वस्यश्च मे यतश्च मे भगश्च मे त्रिविनश्च मे यन्ताश्च मे भक्ताश्च मे क्षेमश्च मे धृतश्च मे विश्वश्च मे महश्च मे वंशश्च मे ज्ञात्रश्च मे सूश्च मे प्रसूश्च मे तीरञ्च मे रजश्च मे अर्जञ्च मे मृदञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवादश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ॐ शान्तिः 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 ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमञ्जमोदोषधे नमः नमस्ते अष्टधन्वने बाहुभ्यां कृते नमः यात यशस्वतमा शिवं बभूवते धनुः शिवासरव्या यातवतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरापातकाशिनी तयानस्तनुभाषन्तमया गिरिशन्ताभिषाकुषीः यामशिञ्जरिशन्तहस्ते धर्ष्यस्तवे शिवाञ्जरित्रतां कुर्माभिपुंसि पुरुषं जगतु शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिच्छगदयक्ष्मगुं सुमना असतु अभ्यवोददशवक्ता प्रथमोदयिव्योऽक्षतु अभिगुश्च सर्वाञ्जभयं सर्वा आस्तयातधान्यः असौ यस्ताम्रवर्णकबभ्रस्वमङ्गलः देवदेवादिरुद्राभितो विश्वश्रुतास्तहस्रतो वै इमदे असौर्यो उदर्पतिनीलपुरीभोगिनोरिकः उदैनन्दोपादृशन्नदृशन्नदहार्यः उदैनं विश्वाभूतानि सर्विश्वामृडयातिनः नमो अस्तनीलग्रीवाय सहस्राक्षाय मेषिषे अथो ये अस्य दत्त्वा नमोदन्तेभ्यो परं नमः नमं च धन्वस्तुम्भयोरात्रियोऽस्यात् यास्ततयः विषवः परासा भगवोपपात् अवदत्यसनस्वं सहस्राक्षसुते शुभे निशीर्य संज्ञानां मुखा शिवनः सुमना भव विस्कन्धनः कपर्दिनो विसर्योपाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधाय नागताय धृष्णवे उभाभ्यां तते नमो बाहुभ्यां तव धन्वरे परिते धन्वनो हेतिरस्मान् वृणप्ति विश्वतः अथो य इषुभिस्तवारे अस्मन्निधे हितम् ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय ॐ सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमो हिरण्यवाहवे सेनाम्ये विशान्तपतये नमो नमो ऋक्षेभ्यो हरिकेशेभ्यः पशूनां नमो नमः सत्पिञ्जराय त्वसीमते पथीनां पतये नमो नमो बभ्रुषाय व्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमः सत्पिञ्जराय त्वसीमते पथीनां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्रायातताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय मनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वानुजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः ॐ नमः शिवाय नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमो सिमभ्यो नक्तञ्चरभ्य प्रवृन्तानां पतये नमो नमः उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः
आयच्छद्भ्यो सृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विद्यन्तीभ्यश्च वो नमो नमः गणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यः निषादेभ्यश्च वो नमो नमः ईशपृभ्यो गन्धपृभ्यश्च वो नमो नमो मृगयभ्यः स्वनिभ्यश्च वो नमो नमः स्वभ्यः स्वपतिभ्यश्च वो नमः ओम नमः शिवाय ओम नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिभिष्टाय च नमो मीढुष्टमाय चेषुमते च नमो हरस्वाय च वामनाय च नमो बृहते च वरशीयसे च नमो वृद्धाय च समृद्धवने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च ओम नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्ठाय च नमो जघन्याय च उद्धन्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च सुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरुक्षिणे च नमो विल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च ओम नमो दुन्दभयाय च हनन्याय च नमो धृष्टवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निसंगिने चेषधिमते च नमः तीक्ष्णे शवे च युधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च लीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च च नमो वेद्याय च विद्युत्याय च नमः ईध्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च ओम हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृंगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम नमस्तीर्थ्याय च पूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च तरणाय च नमः आतार्याय च लात्याय च नमः शिष्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च ओम नमः हिरण्याय च प्रवत्स्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च शून्याय च नमः पन्याय च वर्णशत्याय च नमो पव्रमाणाय च भिघ्नते च नमः आख्यदते च प्रख्यदते च नमो वक्रिकेभ्यो देवागुंहृतयेभ्यो नमो विच्छीनकेभ्यो नमो विचन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः
ओम द्रापे अंधस्पते दरिद्रन्नेललोहिता एषां पुरुषाणां एषां पशूनां माभेर्मा रोमो एषां किंचन ममतु याते रुद्रशिवातनो शिवा विश्वाः भेषजी शिवार्द्रस्य भेषजी तजानो मृडजीवसे इमाकुं रुद्राय तपसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं मुष्टङ्ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनोमयस्कृतिक्षयद्वीराय नमसा विधेमते यच्छञ्चयाश्च मुनिराय च पिता तदस्याम तव रुद्रप्रणीतौ मानो महान्तमुतमानोऽर्धकं मान उक्षन्त मुतमान उक्षितं मानवधीः पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोसुमानो अश्वेशरीरिषः वीरान् मानो रुद्रभावितोऽवधीरः विस्मन्तो नमसा विधेमते आरात्ते गोधन उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च च देव ब्रूह यथा च न शर्म यच्छ विबरुहा सहस्रगङ्गर्तसदैवानमृतन्न भीम मुपहत्रमुग्रं मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः पर्णो रुद्रस्य हेतुर्वृणक्तपरित्वेषस्य दुर्मतिरथायोः अवस्थिरा मुखवद्भ्यस्तनुष्व मेढवस्त्वकायतनयाय मृडया मेढस्तमशिवतमशिवो न सुमना परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकिरित विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोऽन्यमस्मिन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषां सहस्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्चितिकण्ठा सर्वाधः क्षमाचराः नीलग्रीवाश्चितिकण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयावशिखासक्तपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जुनानो ये पथाम्बधिरक्षय ऐलवृदायव्युधः ये तीर्थानि प्रचरन्ति श्रुतावन्तो निसंगिणः य एतावन्तश्च भूयाय पुंसश्च दिशो रुद्रावितस्थिरे तेषां सहस्रयोजनेव धन्वानि तन्मसि ॐ नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये द्वियेषामन्नं वातो वर्षमिषभस्तेभ्यो दश प्राचीर् दश दक्षिणा दश प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते न मृडयन्तु ते जन्तुष्मोयश्च नो द्वेयस्थितं वो जम्भे दधामि ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षि यमामृतातु ॐ एते सहस्रमयितं पाशा मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां निरन्धिरसुरुद्रोमाविशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि ॐ नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवोम् ॐ अग्ना विष्णो सजोषसे मादभ्यन्तवाङ्गिरः युम्नैर्वाचभिरागतम् ॐ वाचश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे कृतिश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे सुश्च मे चित्तं च माधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे हिंगानि च मे स्थानि च मे परूपंसि च मे शरीराणि च मे ॐ
च माधिपत्यञ्च मे मन्युश्च मे धामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वरस्मा च मे द्राभ्या च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मे अर्थं च मे अधीश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे समतिश्च मे ओम शञ्च मे मयश्च मे प्रियञ्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सूश्च मे प्रसूश्च मे शीरं च मे लयश्च मे अर्धं च मे अमृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे मित्रं च मे भयं च मे सुखं च मे शयं च मे सुषा च मे सुदिनं च मे ओम शान्ति शान्ति शान्तिः ओम दक्षिणयोरावृणीमहे गातं यज्ञाय गातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभूमिं विश्वतो वृत्वाप्यतिष्ठत्तशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमातोऽज्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्व उदयेत् पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं यक्रामच्छासनानशने अभि तस्मात् विराट जायता विराजोऽधिपूरुषः स जातोऽत्यरिच्यताश्चात् भूमि मथा पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म युद्धमः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अबद्धनं पुरुषं पशुं तं यज्ञं बर्हिषु प्रोक्षन् पुरुषं जातमग्रतः तेन देवाय जन्ता साध्यार्षयश्च ये तस्मात् यज्ञात् सर्वभूतः संहृतं वृषदाज्यं पशुपुस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूतः अर्थः सामान्यजज्ञिरे छन्दागुंसजज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयादतः गावो हजज्ञिरे तस्मात् जाता अजावयः यत्पुरुषं यदधुः कथिथाप्यकल्पयन् मुखं किमस्य गौ बाहु काबुरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः पृतः ऊरु तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दशश्रोत्रातु तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा भिवदनु यदास्ते धाता पुरस्ताद्यमुदा चहार शक्रः प्रविद्वान् प्रतिशश्च तस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयतन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भूतः पृथक्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः
अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च वप्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञवतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्च गातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः सामे शान्ता शुचकुं शमयतु अन्तरिक्षकुं शान्तं दद्वायुना शान्तं तन्मे शान्तकुं शुचकुं शमयतु यौ शान्ता सादित्येन शान्ता सामे शान्ता शुचकुं शमयतु पृथिवी शान्तिरन्तरिक्षकुं शान्तिर्द्यौ शान्तिर्दिशः शान्ति अवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्ति चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्ति रोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्ति रजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्ति शान्तिरेव शान्ति शान्तिर्मे अस्तु शान्तिः न मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अर्थं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ रमयुतं वासा मृत्योमृत्याय हन्तवे तां यज्ञस्य मायया सर्वान् वयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसुरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो सर्वापमृत्युर्नश्यत्यायुर्वर्धतां दीर्घमायुः ॐ त्रयंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् एते सहस्रमयुतं वासा मृत्योमृत्याय हन्तवे तान् यज्ञस्य मायया सर्वा नव यजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्रीरुद्राय नमः कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् श्री ॐ नमः शिवाय ॐ ज्येष्ठाय नमः श्रीरुद्राय नमः वस्त्रं समर्प्य श्री गन्धां धारयामि ओम भीमस्य देवस्य पत्न्यै नमः महदो देवस्य पत्न्यै नमो नमः निधनपदये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः
ఓం సువర్ణాయ నమః ఓం సువర్ణలింగాయ నమః ఓం దివ్యాయ నమః ఓం దివ్యలింగాయ నమః ఓం భవాయ నమః ఓం భవలింగాయ నమః ఓం సర్వాయ నమః ఓం సర్వలింగాయ నమః ఓం శివాయ నమః ఓం శివలింగాయ నమః ఓం ప్రథమం శైలపుత్ర్యై నమః ద్వితీయం బ్రహ్మచారిణ్యై నమః తృతీయం చంద్రఘంటాయై నమః పుష్మాండే చతుర్థాయై నమః ఓం పంచమం స్కందమాత్రే నమః షష్ఠం కాత్యాయన్యై నమః సప్తమం కాలరాత్రయై నమః అష్టమం మహాగౌర్యై నమః నవమం సిద్ధిదాత్రయై నమః శ్రీ మహాకాళీ మహాలక్ష్మీ మహాసరస్వతి స్వరూపిణ్యై నమో నమః ఓం శ్రీరుద్రాయ నమః ఓం ఉమాద్రాయ నమః సనార్థం కదలీఫలపూర్వక నారికేల చక్రపూర్వక శుష్క ఖర్జూర సమేత శుష్క ద్రాక్షాన్నవేదయం ప్రాణాయ స్వహ పానాయ స్వహం యానాయ స్వహం దానాయ స్వహం సమానాయ స్వహ మధ్యే మధ్యే పానీయం సమర్పయామి कर्पूरानंदमंगल दिव्य वैभव निराजनंदरसयामि निराजनांतरे शुद्धाचम्यं समर्पयामि नमस्करोमि ओम श्री